ओम नमो भगवते वासुदेवाय अथ त्रयोविंशतितमोऽध्यायः बादरायणी उवाच स एवमाशंसित उद्धवेन भागवत मुख्येन दाचारह मुख्यः सभाजयन् भृत्यवचो मुकुन्दः तमाबभाषे श्रवणीय वीर्यः श्रीभगवानुवाच बार्हस्पत्य स वैनात्र साधुर्वै दुर्जनेरितैः दुरुक्तैर्भिन्नमात्मानं यः समाधातुमीश्वरः न तथा तप्यते विद्धः पुमान् बाणैः सुमर्मगैः यथा तुदन्ति मर्मस्था ह्यसतां परुशेषवः कथयन्ति महत्पुण्यमितिहासमिहोद्धव तमहं वर्णयिष्यामि निबोध सुसमाहितः केनचिद् भिक्षुणा गीतं परिभूतेन दुर्जनैः स्मरता धृतियुक्तेन विपाकं निजकर्मणां अवन्तिषु द्विजः कश्चिदासीदाढ्यतमः श्रिया वार्तावृत्तिः कदद्यस्तु कामी लुब्धोऽतिकोपनः ज्ञातयोऽतिथयस्तस्य वाङ्मात्रेणापि नार्चिताः शून्यावसथ आत्मापि काले कामैरनर्चितः दुःशीलस्य कदर्यस्य द्रुह्यन्ते पुत्रबान्धवाः दारादुहितरो भृत्या विषण्णा नाचरन् प्रियं तस्यैवं यक्षवित्तस्य च्युतस्योभयलोकतः धर्मकामविहीनस्य चुक्रुधुः पञ्चभागिनः तदवध्यानविस्रस्तपुण्यस्कन्धस्य भूरिद अर्थोऽप्यगच्छन्निधनं बह्वायासपरिश्रमः ज्ञातयो जगृहुः किञ्चित् किञ्चिद्दस्य व उद्धव दैवतः कालतः किञ्चिद् ब्रह्मबन्धोर्नृपार्थिवात् स एवं द्रविणे नष्टे धर्मकामविवर्जितः उपेक्षितश्च स्वजनैः चिन्तामापदुरत्ययाम् तस्यैवं ध्यायतो दीर्घं नष्टरायस्तपस्विनः खिद्यतो बाष्पकण्ठस्य निर्वेदः सुमहानभूत् स चाहेदमहो कष्टं वृथात्मा मेऽनुतापितः न धर्माय न कामाय यस्यार्थाय स ईदृशः प्रायेणार्थाः कदर्याणां न सुखाय कदाचन इह चात्मोपतापाय मृतस्य नरकाय च यशो यशस्विनां शुद्धं श्लाघ्या ये गुणिनां गुणाः लोभः स्वल्पोऽपि तान् हन्ति श्वित्रोरूपमिवेप्सितम् अर्थस्य साधने सिद्धे उत्कर्षे रक्षणे व्यये नाशोभभोग आयासस्त्रासश्चिन्ताभ्रमो नृणां स्तेयं हिंसानृतं दम्भः कामः क्रोधः स्मयो मदः भेदो वैरमविश्वासः संस्पर्धाव्यसनानि च एते पञ्चदशानर्था ह्यर्थमूलामता नृणां तस्मादनर्थमर्थाख्यं श्रेयोऽर्थी दूरतस्त्यजेत् भिद्यन्ते भ्रातरो दाराः पितरः सुहृदस्तथा एकास्निग्धाः काकिनिना सद्यः सर्वेरयः कृताः अर्थेनाल्पीयसाह्येते संरब्धादीप्तमन्यवः त्यजन्त्याशु स्पृधो घ्नन्ति सहसोत्सृज्य सौहृदं लब्ध्वा जन्मामरप्रार्थ्यं मानुष्यं तद्विजाग्र्यतां तदनादृत्य ये स्वार्थं घ्नन्ति यान्त्यशुभां गतिं स्वर्गापवर्गयोर्द्वारं प्राप्य लोकमिमं पुमान् द्रविणे कोऽनुषज्जेत मर्त्योऽनर्थस्य धामनि देवर्षिपितृभूतानि ज्ञातीन् बन्धूंश्च भागिनः असंविभज्य चात्मानं यक्षवित्तः पदत्यधः व्यर्थयार्थेहया वित्तं प्रमत्तस्य वयोबलं कुशला येन सिद्ध्यन्ति जरठः किन्नु साधये कस्मात् संक्लिश्यते विद्वान् व्यर्थायार्थेहयासकृत् कस्यचिन्मायया नूनं लोकोऽयं सुविमोहितः किं धनैर्धनदैर्वा किं कामैर्वा कामदैरुत मृत्युना ग्रस्यमानस्य
कर्मभिर्वोत जन्मदैहि नूनं मे भगवां स्तुष्टः सर्वदेवमयो हरिः येन नीतो दशामेतां निर्वेदश्चात्मनः प्लवः सोऽहं कालावशेषेण शोषयिष्यङ्गमात्मनः अप्रमत्तो अखिलस्वार्थे यदि स्यात् सिद्ध आत्मनि तत्र मामनुमोदेरन् देवास्त्रिभुवनेश्वराः मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् श्रीभगवानुवाच इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः उन्मुच्य हृदयग्रन्थीन् शान्तो भिक्षुरभून्मुनिः स चचार महीमेतां संयतात्मेन्द्रियानिलः भिक्षार्थं नगरग्रामानसङ्गोऽलक्षितो विशत् तं वै प्रवयसं भिक्षुम् अवधूतमसज्जनाः दृष्ट्वा पद्यभवन्भद्र बह्वीभिः परिभूतिभिः केचित् त्रिवेणुं जगृहुः एके पात्रं कमण्डलुं पीठं चैके अक्षसूत्रं च कन्धां चीराणि केचन प्रदाय च पुनस्तानि दर्शितान्याददुर्मुनेः अन्नं च भैक्ष्यसम्पन्नं भुञ्जानस्य सरित्तटे मूत्रयन्ति च पापिष्ठाः ष्ठीवन्त्यस्य च मूर्धनि यतवाचं वाचयन्ति ताडयन्ति न वक्ति चेत् तर्जयन्त्यपरे वाग्भिः स्तेनोऽयमिति वादिनः बध्नन्ति रज्ज्वा तं केचित् बध्यतां बध्यताम् इति क्षिपन्त्येकेव जानन्त एष धर्मध्वजः शठः क्षीणवित्तः इमां वृत्तिमग्रहीत् स्वजनोज्झितः अहो एष महासारो धृतिमान् गिरिराडिव मौनेन साधयत्यर्थं बकवदृढनिश्चयः इत्येके विहसन्त्येनमेके दुर्वातयन्ति च तं बबन्धुर्निरुधुः यथा क्रीडनकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च यत् भोक्तव्यमात्मनोदिष्टं प्राप्तं प्राप्तमबुध्यत परिभूत इमां गाथामगायत नराधमैः पातयद्भिः सुधर्मस्थो धृतिमास्थाय सात्विकीं द्विज उवाच नायं जनो मे सुखदुःखहेतुः न देवतात्मा गृहकर्मकालाः मनः परं कारणमामनन्ति संसारचक्रं परिवर्तयेद्यत् मनोगुणान् वै सृजते बलीयः ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णान्यथ लोहितानि तेभ्यः सवर्णाः श्रुतयो भवन्ति अनीह आत्मा मनसा समीहता हिरण्मयो मत्सख उद्विचष्टे मनः स्वलिङ्गं परिगृह्य कामान् जुषन्निबद्धो गुणसङ्गतोऽसौ दानं सुधर्मो नियमोऽयमश्च श्रुतं च कर्माणि च सद्व्रतानि सर्वे मनो निग्रहलक्षणान्ताः परो हि योगो मनसः समाधिः समाहितं यस्य मनः प्रशान्तं दानादिभिः किं वद तस्य कृत्यम् असंयतं यस्य मनो विनश्यद्दानादिभिश्चेदपरं किमेभिः मनोवशेऽन्ये ह्यभवन् स्म देवा मनश्च नान्यस्य वशं समेति भीष्मो हि देवः सहसः सहीयान् युञ्ज्याद्वशेतं स हि देवदेवः तं दुर्जयं शत्रुमसह्यवेगमरुन्तुदं तन्न विजित्य केचित् कुर्वन्त्यसद्विग्रहमत्रमर्त्यैः मित्राण्युदासीनरिपून्विमूढाः देहं मनोमात्रमिमं गृहीत्वा ममाहमित्यन्धधियो मनुष्याः एषोऽहमन्योऽयमिति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति जनस्तु हेतुः सुखदुःखयोश्चेत् किमात्मनश्चात्रः भौमयोस्तत् जिह्वां क्वचित् सन्दशति स्वदद्भिः तद्वेदनायां कथमाय कुप्येत् दुःखस्य हेतुः यदि देवतास्तु किमात्मनस्तत्र विकारयोस्तत् यदङ्गमङ्गेन निहन्यते क्वचित् क्रुध्येत कस्मै पुरुषः स्वदेहे आत्मा यदि स्यात् सुखदुःखहेतुः किमन्यतस्तत्र निजस्वभावः न ह्यात्मनोऽन्यद्यदि तन्मृषा स्यात्
क्रुध्येत कस्मान्न सुखं न दुःखं गृहानिमित्तं सुख दुःखयोश्चेत् किमात्मनोजस्य जनस्य ते वै ग्रहैर्ग्रहस्यैव वदन्ति पीडां क्रुध्येत कस्मै पुरुषस्ततोऽन्यः कर्मास्तु हेतुः सुख दुःखयोश्चेत् किमात्मनस्तद्धि जडा जडत्वे देहस्त्वचित् पुरुषोऽयं सुपर्णः क्रुध्येत कस्मै न हि कर्ममूलम् कालस्तु हेतुः सुख दुःखयोश्चेत् किमात्मनस्तत्र तदात्मकोऽसौ नाग्नेऽर्हि तापो न हिमस्य तत् स्यात् क्रुध्येत कस्मै न परस्य द्वन्द्वम् न केनचित् क्वापि कथञ्जनास्य द्वन्द्वोपरागः परतः परस्य यथाहमः संसृतिरूपिणः स्यादेवं प्रबुद्धो न बिभेति भूतैः एतां स आस्थाय परात्मनिष्ठामध्यासितां पूर्वतमैर्महर्षिभिः अहं तरिष्यामि दुरन्तपारं तमो मुकुन्दाङ्घ्रिनिषेवयैव श्रीभगवानुवाच निर्विद्यनष्टद्रविणो गतक्लमः प्रव्रज्य गां पर्यटमान इत्थं निराकृतोऽसद्भिरपि स्वधर्मात् अकम्पितो मुं मुनिराह गाथां सुखदुःखप्रदो नान्यः पुरुषस्यात्मविभ्रमः मित्रोदासीनरिपवः संसारस्तमसः कृतः तस्मात् सर्वात्मना ताता निगृहाणमनोधिया मय्यावेशितया युक्त एतावान् योगसङ्ग्रहः य एतां भिक्षुणा गीतां ब्रह्मनिष्ठां समाहितः धारयन् श्रावयन् शृण्वन् द्वन्द्वैर्नैवाभिभूयते श्रीहरये नमः इति श्रीमद्भागवते महापुराणे एकादशस्कन्धे त्रयोविंशतितमोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।